नमांसि वरुण महोदय। नमांसि। अन्येभ्यः अहं वदामि भवतः विषये। वरुण भारद्वाज, सः मम प्रारम्भकक्षायां छात्रः आसीत्। इदानीं तेन सह अहं संस्कृते सम्भाषणं करोमि। किञ्चित् वार्तालापम् आवां कुर्वः। So he was my student in the Prarambha course. He has finished it. For 4 months he attended regularly and he finished it. So now we are just going to do a conversation in Sanskritam. आरम्भं कुर्मः। प्रथमं स्वपरिचयं कृपया ददातु। भवान् किं कार्यं करोति, कुत्र वसति इत्यादि। अहम् एक्सेंचर संस्थायां प्रबन्धविश्लेषकः अस्मि। प्रबन्धविश्लेषकः मीन्स् मैनेजमेंट कंसल्टेंट। अहं न जानामि यदि अनुवादः समीचीनः वा न वा, दट्स् वै अहं मैनेजमेंट कंसल्टेंट अपि वदामि। समीचीनः अस्ति। पूर्वं बेङ्गलूरुस्य विश्वविद्यालयं गत्वा केचन वर्षाः जालतन्त्रज्ञः अपि आसम्। तस्मिन् समये अहं सिस्को संस्थायां तन्त्रज्ञः आसम्। अर्थात् नेटवर्क इंजीनियर कार्यम् अहं कृतवान्। अहम् इदानीं बेङ्गलूरु नगरे वसामि। अहं पुरातत्वशास्त्रे अपि किञ्चित् शोधं कृतवान्। उपाधिपत्रम् अपि प्राप्तवान्। सो डिप्लोमा इन आर्कियोलॉजी अहं। अद्भुतं। कुतः कृतवान् डिप्लोमा इन आर्कियोलॉजी? मुम्बै नगरे एकः संस्था अस्ति। ओ, ततः कृतवान्। ततः कृतवान्। अस्तु। अहं किमर्थं संस्कृतं पठति चेत् पुरातत्वशास्त्रविषये मम रुचेः एककारणम् अस्ति। यत् अहं संस्कृतभाषायां प्रवीणः भवितुम् इच्छामि। यतः अधिकतया भारतीय ऐतिहासिकाः संस्कृतं न जानन्ति। तर्हि अस्माकम् इतिहासः विकृतः जातः। ते अशुद्ध निगमनं कुर्वन्ति, परन्तु वयं तेषां विरोधं कर्तुम् असमर्थाः स्मः। यतः अस्माकम् आधारः दृढः नास्ति। अहं भारतीय इव चिन्तयितुम् इच्छामि। अहं दट् इस् सेकेण्ड् रीजन्, द्वितीयकारणम्। अहं यथा यथा अधिकम् आङ्ग्लभाषायां वदामि, शृणोमि च, तथा तथा मम संस्कृतिना सह सम्बन्धः न्यूनं भवति इति अनुभवामि। अतः महामारी समये चतुर्भ्यः वर्षेभ्यः पूर्वं यदा मया ज्ञायते संस्कृतभारती संस्था अस्ति इति, तदा अहं तेषां ऑनलाइन कक्षायां गन्तुं प्रारब्धवान्। तेषां शिक्षणपद्धत्या अहं बहु प्रेरितः अभवम्। विद्यालयेषु अपि संस्कृतस्य पाठनं तथैव कर्तव्यम् इति मम मतम्। वस्तुतः संस्कृत इन 5 मिनिट्स यूट्यूब प्रणाली अहं दृष्टवान् महामारी समये। ततः अहं यूट्यूब प्रणाल्याः चालिका सन्ध्या भगिनीं पृष्टवान् यत् कथम् अहम् अपि तादृशेषु कार्येषु भवेयम् इति। भगिनी एव मां संस्कृतभारती प्रति मार्गदर्शितवती। उत्तमम्। बहु सम्यक् अस्ति। संस्कृत इन 5 मिनिट्स् अहमपि पश्यामि। लघु लघु नाटकानि हास्यभरितानि अपि भवन्ति। बहु रुचिकरम् अस्ति। किमर्थं भवान् संस्कृतं पठति? कस्मात् कारणात् संस्कृतं पठितुम् ऐच्छत्? पुरातत्वशास्त्र एकविषयं। द्वितीयविषयं अहं भारतीय इव चिन्तयितुम् इच्छामि। आङ्ग्लभाषायां एफेक्ट् प्रभावः न्यूनं कर्तुम् इच्छामि। अस्तु। मम संस्कृतकक्षायाः विषये कथं ज्ञातवान्? भवत्याः पूर्वतन्या छात्रया भवत्याः प्रशंसा मया श्रुता। सा वाच्यसंस्कृते अतीव प्रवीणा आसीत्। अतः अहं तां पृष्टवान् यत् सा कुत्र शिक्षितवती इति। सा एव वदति
शुभा महोदय बहु बहु सम्यक् पाठितवती। अस्तु, मम प्रारम्भः इति कक्षायां भवतः अनुभवः कथम् आसीत्? यद्यपि अहं विद्यालये संस्कृते कुशलः आसम्, तत्र कदापि वाचसा वार्तालापं कर्तुं न शिक्षितवान्। भवत्याः प्रारम्भः कक्षा वाक्यनिर्माणं कर्तुं शक्तिं च आत्मविश्वासं च प्राप्तुं मम सहायं कृतवान्। भवत्याः पाठ्यक्रमः सुव्यवस्थितः अस्ति बहु। So what I mean is it's very well structured. यदि अद्य अहं वाक्यानि रचयितवान्, इट् इस् बिकास् आफ् द करिक्युलम्। धन्यवादः। मम कक्षायाः भवते उपयोगः अभवत् इति मम सन्तोषः अस्ति। केचन कक्षायां नामाङ्कनं कुर्वन्ति, धनमपि यच्छन्ति, परन्तु मध्ये एव पठनं स्थगयन्ति। अहम् अवगच्छामि यत् अन्यकार्याणि, अन्यकार्याधिपत्तिः सर्वेषामपि भवत्येव, जीवनम् इत्युक्ते किमपि भवत्येव। भवतः अपि तथा अन्यकार्याणि मध्ये विघ्नाः च स्युः। भवान् तु एकां कक्षामपि न त्यक्तवान्, अहं स्मरामि। कथं भवता एवं शक्यम् अभूत्? अन्येभ्यः किमपि उपायं, निर्देशं वा दातुम् इच्छति चेत् कृपया ददातु। वस्तुतः महोदय, अहमपि दोषी अस्मि यत् मध्ये एव पठनं स्थगयितवान्। भवत्याः प्रारम्भः इति कक्षायां पूर्वं संस्कृतभारती कक्षायाम् अहं बहुवारं विरमितवान्। किमर्थम् इति पृच्छसि चेत् वस्तुतः अहं भीतः अभवम्। यदा कदापि अहं गृहपाठं कर्तुं न शक्यते स्म तदा। ततः परं यदा अन्येषां मम अपेक्षया उत्तमं संस्कृतं वक्तुं शक्यते, तथापि अहं तत् स्तरं प्राप्तुं न शक्नोमि इति लज्जितः अभवान्। कदाचित् गृहकार्यं, कार्यालयकार्यं च बाधकं भविष्यति। अहमपि एतस्य सर्वस्य अनुभवं कृतवान्, परन्तु अहं स्वलक्ष्यं निश्चयं च न त्यक्तवान्। मम संस्कृत अध्ययने बहवः विरामः अभवन्, तथापि अहं स्पष्टं द्रष्टुं शक्यते यत् 4 वर्षेभ्यः पूर्वस्य अपेक्षया मम संस्कृतभाषणं समीचीनम् अस्ति। अद्यापि मम वाच्यसंस्कृते प्रगतेः प्राप्यार्थं दूरं गन्तव्यं, परन्तु यदि अहं कर्तुं शक्नोमि तर्हि भवन्तः अपि कर्तुं शक्नुवन्ति इति अहं वक्तुं इच्छामि। त्वं प्रयतिष्यसे चेत् वर्धिष्यसे। इफ् यू ट्रै यू विल् डू। गर्वं त्यक्त्वा पुनः पाठ्यक्रमं स्वीकरोतु। पुनः धनं दत्त्वा अधिकं दृढनिश्चयाः भवन्तु। भवन्तः अग्रिमे प्रयासे उत्तमं करिष्यन्ति। सम्भाषणानि शृण्वन्तु, तथैव भाषा शिक्ष्यते। संस्कृत इन 5 मिनिट्स विहाय अहं वेदिका यूट्यूब प्रणाली अपि निर्देशयामि। तत्र बहु मधुराणि गीतानि द्वारा संस्कृतं पाठयति। अन्यत् एका यूट्यूब प्रणाली अपि अस्ति, संस्कृत श्री इति। तत्र बालीवुड, टॉलीवुड, कॉलीवुड, सैंडलवुड इत्यादि गीतानि संस्कृते गायन्ति। एतत् सर्वम् अन्येभ्यः उपयोगकारी भवति। शृण्वन्ति चेत् अधिकं संस्कृतं शृण्वन्ति चेत् सुलभतया आगच्छति। अस्तु अस्तु, बहु सम्यक् उक्तवान्। अन्येभ्यः अपि प्रेरणा भविष्यति इति मम विश्वासः अस्ति। संस्कृतं पठित्वा अग्रे किं करणीयम् इति भवतः योजना अस्ति? अहं बहु कार्याणि कर्तुम् इच्छामि। न निश्चितं यत् अहं सफलः भविष्यामि वा, किन्तु अहं प्रयत्नेन करिष्यामि। प्रथम संस्कृतस्य ज्ञानस्य उपयोगेन तिबेत्, मंगोलिया, बर्मा, थाईलैंड इत्येतयोः विषये
शोधं कर्तुं शक्यते. So in history, more research is needed in these countries. So संस्कृत ज्ञात्वा अहं एतानि सर्वाणि पठनं कर्तुं इच्छामि. हा, द्वितीय योजना। इनिशिएटिव और कार्यं हा, भारते अनेकानि अनुवादरहित पाण्डुलिप्यानि सन्ति. कौटिल्य अर्थशास्त्रं अपि भाग्यवशतात् एव लब्धम्. We got it by chance. If we did not have it, we would not even know it exists. किम् अन्ये अपि एतादृशाः पाण्डुलिप्याः अन्वेषणं प्रतीक्षन्ते अहं ज्ञातुम् इच्छामि. Are there any others we should be able to search? तृतीयकार्यं अधिकयुवकानां वाच्यसंस्कृतं ग्रहीतुम् आवश्यकता वर्तते. अहं यूट्यूब् चलचित्रं मध्ये सहायं कर्तुम् इच्छामि. सर्वे संस्कृतप्रणाल्यः एकत्र आगच्छन्ति चेत् वयं किमपि अद्भुतं कर्तुं शक्नुमः इति अहं मन्ये. The youth need to be more involved in learning Sanskritam. So अहं कुछ I want to do something, right? अहं बहु सहायं कर्तुम् इच्छामि. बहु सन्तोषः, बहु सम्यक्. भवानपि एकं यूट्यूब् चैनल् आरब्धुं शक्नोति. न महोदय, multiple channels is not the solution. बहु चैनल प्रणाल्यः अस्ति चेत् व्यूअर्शिप् दर्शनानि न्यूनम् आगतवान् इति अहं मन्ये. So I don't think that is परन्तु the बहु एवं वाहिन्यः सन्ति चेत् विविधरीत्या संस्कृतस्य प्रतिपादनं कर्तुं शक्यते. सत्यं वदति इदानीं महोदय. संस्कृतश्री गीतद्वारा संस्कृतस्य प्रतिपादनं करोति, संस्कृत in 5 minutes नाटकद्वारा करोति. एवं एकैकमपि एकैकरीत्या भवति. भवता सत्यं वदति, परन्तु अहं चिन्तयामि यदि सर्वे एकत्र आगच्छन्ति तर्हि वेल्यू मूल्यं अधिकं आगतः. तत् सत्यं. सर्वे यथा भवान् उक्तवान् पूर्वं वयं परस्परं न जानीमः. इदानीम् अहं सन्ध्या भगिनीं तया सह न उक्तवती अस्मि, परन्तु मिलित्वा किञ्चित् चर्चां सर्वं कुर्मः चेत् अत्युत्तमं भवति. अहमपि प्रयत्नं करोमि. अस्तु. बहु सन्तोषः अभवत् भवता सह उक्त्वा. भवान् बहु सम्यक् संस्कृतेन उक्तवान्. तत् श्रुत्वा मम बहु आनन्दः अभवत्. अन्यान् अपि एतत् प्रेरयति इति अहं चिन्तयामि. बहु धन्यवादः. एतत् पाड्कास्ट् भवान् आगतवान्, बहु सम्यक् उक्तवान्. कक्षायाम् अपि भवान् अत्युत्तमः छात्रः आसीत्. बहु उत्साहेन भागम् ऊढवान् कक्षायाम्. एकैकस्यां कक्षायामपि बहु उत्साहेन भागम् ऊढवान्. बहु सम्यक्. अहं एषः वक्तुम् इच्छामि, यदि कोऽपि वार्तालापं कर्तुम् इच्छामि चेत् लिङ्क्डिन् मध्ये मेसेज् प्रेषयतु. अस्तु. कोऽपि संस्कृतेन वार्तालापं कर्तुम् इच्छति चेत् वरुण् महोदय अस्ति. तस्मै मेसेज् प्रेषयन्तु. वरुण् भारद्वाज कार्तिकेयन् एवमेव अस्ति वा लिङ्क्डिन् मध्ये? अस्तु. अवश्यं चेत् लिङ्क् स्थापयामि डिस्क्रिप्शन् मध्ये लिङ्क् स्थापयामि. केऽपि इच्छन्ति चेत् सम्पर्कं कुर्वन्तु. अत्युत्तममेव. एवं कोऽपि अस्ति चेत् सम्भाषणं कर्तुं बहु उपयोगकारी भवति.
अस्तु। धन्योऽस्मि महोदय। मम आ, सौभाग्यमस्ति। या, अस्तु। राम राम। राम राम।